रुद्राध्याये स्मृता रुद्रास्तैः सर्वैश्च समावृतः। रुद्राध्याये स्मृता रुद्रास्तैः सर्वैश्च समावृतः। रुद्राणी कोटिसहितो भद्रकाल्यादिमातृभिः। रुद्राणी कोटिसहितो भद्रकाल्यादिमातृभिः। नानाशक्तिसमाविष्टडामर्यादिगणावृतः। नानाशक्तिसमाविष्टडामर्यादिगणावृतः। वीरभद्रादिसहितो रुद्रो राजन् विराजते। वीरभद्रादिसहितो रुद्रो राजन् विराजते। मुण्डमालाधरो नागवलयो नागकन्धरः। मुण्डमालाधरो नागवलयो नागकन्धरः। व्याघ्रचर्मपरिधानो गजचर्मोत्तरीयकः। व्याघ्रचर्मपरिधानो गजचर्मोत्तरीयकः। चिताभस्माङ्गलिप्ताङ्गः प्रमथादिगणावृतः। चिताभस्माङ्गलिप्ताङ्गः प्रमथादिगणावृतः। निनदण्डमरुध्वानैर्बधिरीकृतदिङ्मुखः। निनदण्डमरुध्वानैर्बधिरीकृतदिङ्मुखः। अट्टहासास्फोटशब्दैः सन्त्रासितनभस्तलः। अट्टहासास्फोटशब्दैः सन्त्रासितनभस्तलः। भूतसङ्घसमाविष्टो भूतावासो महेश्वरः। भूतसङ्घसमाविष्टो भूतावासो महेश्वरः। ईशानदिक्पतिः सोऽयं नाम्नां चेशान एव च। ईशानदिक्पतिः सोऽयं नाम्नां चेशान एव च। इति श्रीमद्देवी भागवते महापुराणे द्वादशस्कन्धे मणिद्वीपवर्णनं नाम 10मोऽध्यायः।